प्रिय भक्तों, जय भगवान सूर्यदेव की जय। भक्तों, भगवान सूर्यदेव प्रकाश के देवता हैं, इसीलिए इनकी पूजा अर्चना करने से आपको जीवन में नाम यश ख्याति प्राप्त होता है और आप भी सूर्य की तरह चमकने लगते हैं। इसीलिए भक्तों, आप चाहे किसी भी क्षेत्र में हो, अगर आप वहाँ बड़ा नाम कमाना चाहते हैं, सभी लोगों से अलग होकर सूर्य की तरह चमकना चाहते हैं, तो आपको भगवान सूर्यदेव को प्रसन्न करना अति आवश्यक है। इसके लिए आपको भगवान सूर्यदेव को हर दिन अर्घ प्रदान करना चाहिए। सूर्यदेव को जल प्रदान करें और अपने पिता के साथ अपना संबंध अच्छे बनाए रखने की पूर्ण चेष्टा करें। इससे सूर्यदेव बहुत ही ज़्यादा प्रसन्न होते हैं और आपको नाम यश ख्याति धन धान्य प्रदान करते हैं। तो चलिए भक्तों, देर किस बात की, इस दिव्य और चमत्कारी भगवान सूर्यदेव के मंत्र को शुरू करते हैं। मंत्र कुछ इस प्रकार है। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्। जपा कुसुम सकांसं
काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं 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 काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्
जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं
प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं
काश्यपेयं महागतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं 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 काश्यपेयं महागतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्
जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुम सकांसं काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि
प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं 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 प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमो
जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् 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 जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि
काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं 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 काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम्
जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं
जपाकुसुमसकांसं काश्यपेयं महाभूतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् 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 जपाकुसुमसकांसं काश्यपेयं
काश्यपेयं महागुतिं तमोरिं सर्वपापघ्नं प्रणोत्योऽस्मि दिवाकरम् जपाकुसुमसकांसं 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 काश्यपेयं महागुतिं